हरिओम ओम श्री परमात्मने नमः। अत प्रतकोचायः अर्जुन विषादयो धृतराष्ट्र उवाच कर्मक्षेत्रे कुरुक्षेत्रे समवेतायुयुत्सवः मम पापाण्डवाश्चैव किम कुर्वद सञ्जय। सञ्जय उवाच दृष्ट्वा तु पाण्डवानीकं युग्मं दुर्योधनस्तथा आचार्यमुपसंसप्य राजा वचनमब्रवीत् पश्यैता पाण्डुपुत्राणाम् आचार्यमगतिं समुं व्युढामृतपुत्रेण तपशिष्येण धीमता अग्रशूरामहेश्वासाः भीमार्जुनतमायुधि युयुधानो विराटश्च त्रिपदश्च महारथः अन्ये च पुष्पके पुष्पे कीटानः काशीराजश्च वीर्यवान् उरुचित्कुन्दिभोजश्च चैद्यश्च नरपुङ्गवः युधामन्युश्च विक्रान्तः उत्तमौजाश्च वीर्यवान् सौभद्रो द्रौपदेयाश्च सर्व एव महारथाः। अस्माकं तु विशिष्टाये तानि बोधद्विजोत्तम नायका मम सैन्यस्य सम्यातं पाण्डवीमिते भवान् विष्णुकर्णश्च कृपश्च समितिञ्जयः अश्वत्थामाविकर्णश्च सौमदत्तिस्तदैव च अन्ये च बहवः शूराः मदत्ते त्यक्तजीविताः नानाशस्त्रप्रकरणाः सर्वे युद्धविशारदाः। ॐ तत्तदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे अर्जुनविषादयोगो नाम प्रथमोऽध्यायः। हरिः ओं श्रीगुरुभ्यो नमः। हरिः ओम्।